ते भद्रामि रक्षमाचल पूर्ण एतस्य राज्य आघासन राज्य वासो मे नयजते देवसुवा मेधानि हवे गुंजे भवन्ते एतावन्तो वै देवानागुं सवाः त एवास्मै सवान् प्रयच्छन्ते एनं पुनः सुवन्ते राज्याय देवसुराजा भवति श्री महाकाली महालक्ष्मी महासरस्वत्यात्मिकायै श्री गंगादि सर्वतीर्थ देवताभ्यो नमः वेदोत्तम कर्पूर नीराजनंदर सजामि दीपतये हर हर महादेव प्रोक्तो वेदांते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः गौरीर्मिमायतलीला नितक्षत्येकपदी द्विपदी चतुष्पदी अष्टापदी नवपदी बभूवुषि सहस्राक्षर परमेव्योमन् सक्तुमिव तित उना पुनन्तो यत्र धीरामधावाजमक्रता अत्रा सखाय सज्ञानि भद्रैषा लक्ष्मीर्निहिताधिवाजे प्रणो देवे सरस्वदेवाजे भर्वाजनेवते काले वर्षतु पर्जन्यः पृथिवी सस्यशालिने देशोऽयं क्षोभरेतो ब्राह्मणा सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधनास्तधनास्सन्तु वन्तु शरदां स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय मार्गेण महीं महेशा गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु गङ्गे च यमुने चैव गोदावरि सरस्वती नर्मदे सिन्धु कावेरि जलेऽस्मिन् सन्निधिं सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरिनारायणि नमोऽस्तु ते पुरुषश्चन्द्रिजाजश्येवेन्द्रिजे प्रतिष्ठति नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इषस्य वदमा शिवं बभूवते धनुः शिवाशरव्या यात वदया नो रुद्रमृय अघोरेभ्य घोरचरेभ्यः सर्वेभ्यः सर्वसर्वेभ्य नमस्ते अस्तु रुद्ररूपेभ्यः
ಮಾರು ಮಾರು.